पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं दधाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। हरिः ओम् श्रीगुरुभ्यो नमः। महान् सन्तोषः भगिनी, उत्तमम्। कृपया सर्वे म्यूट् मध्ये गच्छन्तु। वयं तद्धितविषये पठन्तः स्मः। ह्यः वर्गः आसीत् अस्मिन् विषये। तद्धितः एका वृत्तिः, अतः यदा तद्धितपदं भवति तत्र विग्रहवाक्यं भवति। अनन्तरं तद्धितप्रत्ययः प्रातिपदिकात् परे योजयामः। वास्तविकरीत्या पदस्य परे एव योजनीयविषयः। तादृशमेव वयं कुर्मः। किन्तु यदा नूतनप्रातिपदिकस्य निर्माणं भवति तदा नियमाः उक्ताः। यद्यपि पदम् अस्ति तथापि तस्य सुप् निष्कासनीयं, तदनन्तरं प्रातिपदिकस्तरे आनेतव्यं, तदनन्तरं प्रत्ययस्य योजनं भवति इति। अतः एव वयं सामान्यतया तद्धितप्रत्यय प्रातिपदिकात् परे योजयामः इति वदामः। किन्तु पाणिनिना यत् उक्तं तद् पदस्तरे, कारणं सामर्थ्यम् आवश्यकम् इति वदति। सामर्थ्यम् इत्युक्ते सम्बन्धः, किमपि एकः सम्बन्धः, तस्य अपत्यम् अथवा तस्य निवासः अथवा तस्य भावः, तस्य वर्णः, किमपि एकः सम्बन्धः आवश्यकः इति वदति। सम्बन्धः कथं वयं ज्ञातुं शक्नुमः? सम्बन्धविषये विभक्तिकारणात् एव वयं ज्ञातुं शक्नुमः। सर्वविभक्ति निष्कासितं चेत् सम्बन्धः न दृश्यते एव। अतः दशरथस्य पुत्रः, अतः दशरथस्य पुत्रः सम्बन्धः अस्ति, पुत्रः दशरथः इति। अतः पुनः दशरथस्य प्लस् इञ्ज् इति तद्धितप्रत्ययं योजयामः। पुनः दशरथस्य तस्य दशरथ प्लस् ञस् इति सुप्, षष्ठी एकवचन सुप् प्लस् इञ्ज्। अनन्तरं तद् प्रक्रियाविषये पुनः तद् सुप् निष्कासनीयः, दशरथ प्लस् इञ्ज्। इञ्ज् ञित् इति कारणात् आदिवृद्धिः, अतः दाशरथी इति प्रातिपदिकं। पुनः सुप् योजयित्वा दाशरथिः इति पदं मिलति। दाशरथिः तस्य विग्रहवाक्यं दशरथस्य अपत्यं पुमान्। लौकिकरीत्या वदामः चेत् दशरथस्य पुत्रः दाशरथिः। किन्तु यदा विग्रहवाक्यं लिखामः तदा दशरथस्य अपत्यं पुमान् इति वक्तव्यम्। एतत् सर्वं वयं ह्यः दृष्टवन्तः। पुनः अन्य एकः विषयः, तद्धितप्रत्ययः अस्माकं विवक्षा, वक्तुः इच्छा। निश्चयेन तद्धितप्रत्ययस्य प्रयोगं करणीयम् इति न उक्तम्। अतः दशरथस्य पुत्रः इति वदतु, वसुदेवस्य पुत्रः अस्मान् रक्षतु इति वदतु, तद् दोषः नास्ति। किन्तु वासुदेवः अस्मान् रक्षतु इति वदति चेत् शोभते, तावदेव। अत्र निश्चयेन तद्धितस्य प्रयोगः करणीयः इति नियमः नास्ति। कारणं पाणिनिसूत्रे उक्तवान् समर्थानां प्रथमात् वा इति। वा इत्युक्ते विकल्पेन भवति इति। सर्वत्र विकल्पः भवति वा? न भवति। इदानीं पश्यतु, तिङ् प्रत्ययः, तिङ् प्रत्ययं वयं कुत्र योजयामः? धातोः परे वयं योजयामः। पठति इति रूपं मिलति। पठति तिङन्तपदं पदं। न अद्य मम इच्छा नास्ति, अहं तिङ् प्रत्ययं न योजयामि, पट् एव स्वीकरोमि। अहं पट् अथवा अहं पठ, त्वं पठ
सः पठ इति वदामि इति अस्ति चेत् अशुद्धं भवति, अङ्गीकारः न भवति। अतः सर्वत्र विवक्षा नास्ति। समसनसमये विवक्षा अस्ति। समसनं कर्तुम् इच्छति चेत् करोतु, नो चेत् न करोतु। नीलं पुष्पम् इति वक्तुम् इच्छति चेत् नीलं पुष्पम् इति वदतु, अथवा समसनं कृत्वा नीलपुष्पम् इति वदतु। तत्र अस्माकं एक विवक्षा अस्ति, किन्तु सर्वत्र तादृशं नास्ति। तादृशमेव सुप्, अहं केवलं राम एव इच्छामि, अतः अहं राम राम इति वदामि। राम रामः सुप् योजनीयं, तदा एव पदं भवति। रामः रामस्य तादृशं तत्र अस्माकं एतद् नास्ति, विकल्परीत्या अनुमतिः नास्ति। एकवारं अहं जम्मू गतवान् अस्माकं संस्कृतभारत्याः कार्यविषये। तत्र भाषा डोग्री इति अहं चिन्तयामि, अथवा अन्य किमपि भाषा। अत्र ग्रामीयजनाः कथं भाषणं कृतवन्तः इत्युक्ते अत्र धातुरूपमेव उक्तवन्तः सामान्यतया। त्वं गच्छ, अहं गच्छ, वयं गच्छ, श्वः गच्छ, ह्यः गच्छ, सर्वं गच्छ एव। अगच्छति, गच्छामि, गच्छति तादृशं नास्ति। तत्र तस्यां भाषायाम् अनुमतिः अस्ति, अत्र नास्ति। अत्र अहं गच्छामि इति एव वक्तव्यं, सः गच्छति इति एव वक्तव्यम्। उदाहरणार्थम् उक्तवान्। अतः अन्य विषयः कः इत्युक्ते एकः सम्बन्धः, किमपि एकः सम्बन्धः आवश्यकः। अस्माकं स्तरे प्रातिपदिकात् परे एक तद्धितप्रत्ययं योजयित्वा तद्धितान्तपदं प्राप्नुमः। तस्मिन् विषये वयं ह्यः प्रथमपाठे किञ्चित् वयं दृष्टवन्तः। तस्य ध्वनिमुद्रणं ये न उपस्थिताः पश्यन्तु। अद्य वयम् अग्रे गच्छामः। अत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु। तद्धितप्रत्ययाः बहवः सन्ति, 281। सर्वेषां विषये अस्माकं पठनं न भवति, तद् कालः न मिलति एव। अतः प्रसिद्ध कानिचन पदानां विषये वयं पठामः, तदपि प्रक्रियाविषये अस्माकं पाठः न भवति। अनन्तरम् अत्र सामान्यतया परिचयः, रूपपरिचयः एव अत्र प्रधानविषयः। अत्र पुस्तके, कोविदपुस्तके वयं पश्यामः चेत् अनन्तरं प्रत्ययानां विषये अपि पूर्णतया कीदृशप्रत्ययः इति न उक्तमस्ति। आ इ ये इति एव वदन्ति, किन्तु पाणिनि प्रत्ययः तादृशं नास्ति। अण् इति प्रत्ययः, अञ् इति प्रत्ययः, इञ् इति प्रत्ययः, ण्यत् इति एकः प्रत्ययः, षञ्ज् इति प्रत्ययः तादृशम् अस्ति। किन्तु वयं तु वदामः या प्रत्ययः, तल् प्रत्ययः। अनन्तरम् अत्र तु लिखितमस्ति ता इति, तत्र प्रत्ययः तु तल्। जनता मध्ये जन प्लस् तल् प्लस् नित्यस्त्रीलिङ्गे इति कारणात् टाप्, अतः जनता इति पदं मिलति। जनता एक्स्प्रेस् बहु परिचितपदमेव। किन्तु तत्र अस्माकं पुस्तके किं दत्तमस्ति इति ता इति प्रत्ययः। ता इति प्रत्ययः नास्ति, ता इति रूपं मिलति। तल् मध्ये लकारस्य लोपः भवति, ता मिलति। अनन्तरं ताप् मध्ये आ मिलति, द्वयोः मेलनेन ता भवति। ता इति एकप्रत्ययः, अत्र प्रत्ययद्वयम् अस्ति। किन्तु वयं प्रक्रियाविषये अस्माकं ज्ञानं नास्ति इति कारणात् पुस्तके तादृशं दत्तमस्ति। अतः वयं किम् अवगन्तुं शक्नुमः इति चेत् अत्र कोविदा मध्ये अपेक्षा का, अपेक्षा परिचयः भवतु। एतानि पदानि तद्धितान्तपदानि इति परिचयः भवतु, प्रथमविषयः। द्वितीयविषयः, तद्धितपदानि कथं वयं प्राप्नुमः इत्युक्ते प्रातिपदिकेभ्यः वयं प्राप्नुमः। धातुतः प्रत्ययस्य योजनं न भवति, विरलतया भवति। पचति तमाम् इति भवति। तद् अस्माकं कोविदस्तरे नास्ति, किन्तु अस्ति एव। यदा भाषा इति भवति चेत् तत्र ईदृशाः भवन्ति एव। कारणमपि अस्ति। पाणिनि, अहं पूर्वम् उक्तवान् वा अहं न जाने, तथापि पुनस्मरणरीत्या भवतु। पाणिनि अष्टाध्यायीं रचितवान्, संस्कृतव्याकरणग्रन्थः अष्टाध्यायी। रचनात् पूर्वं सः किं कृतवान्? सर्वत्र अटनं कृतवान्,
जनाः कीदृशं भाषणं कुर्वन्ति, कथं प्रचलति, कीदृशधातवः सन्ति, तस्यां प्रयोगः, लकारः सर्वं सः अनलैस् कृतवान्। अनलैस् कृत्वा एक पद्धतिम् आनीतवान्। अतः ईदृशं भवति चेत् सुलभाय भवति। इतः परं यदा पदानि भवन्ति ईदृशं वयं निर्माणं कुर्मः इति तस्य व्याकरणम् आरम्भस्तरे तद् डिस्क्रिप्टिव् आसीत्। अतः सः न उक्तवान् न इतः परम् अहम् अष्टाध्यायीं लिखामि, अतः एतत् प्रयोगः नास्ति अत्र, तद्धित इत्युक्ते प्रातिपदिकात् परे एव भवितव्यः, अत्र पचति तमां पचति तिङन्तरूपं, तदनन्तरं तद् तमप्रत्ययः न अनुमतिः नास्ति इति सः वक्तुं न इष्टवान्। प्रयोगे अस्ति वा, अस्तु, तदपि सः स्वीकृतवान्। अनन्तरं किं जातम्, अष्टाध्याय्याः प्रभावः यावत् आसीत् इति कारणात् तस्य विषये अनन्तरं वररुचि लिखितवान्, तस्य विषये नोट्स्, कात्यायन, अनन्तरं पतञ्जलिः तस्य विषये भाष्यं लिखितवान्। मुनित्रयं काण्ट्रिब्यूट् कृतवन्तः। सूत्रकारः पाणिनि, अनन्तरं वृत्तिकारः वार्तिकं लिखितवान्, वृत्तिकारः वररुचिः, अनन्तरं भाष्यकारः पतञ्जलि, मुनित्रयं यत् करणीयं तत्र सर्वं ते कृतवन्तः। तदनन्तरं वैयाकरणाः किम् उक्तवन्तः इति इतः परं नो टिङ्करिङ्ग्। पाणिनिना यत् उक्तम् अथवा वररुचिना यत् उक्तम् अथवा पतञ्जलिना यत् उक्तं तदेव भवति, ततोपि अधिकम् अत्र किमपि वयं परिवर्तनं न आनयामः, तदेव व्याकरणम् इति प्रिस्क्रिप्टिव् जातम्। अनन्तरमेव तस्य कालात् परमेव एतत् जातम्। अतः एव सर्वदा यत्र कुत्रापि वयं पश्यामः अत्र अन्यरीत्या भवति। निश्चयेन एतत् इति वक्तुं न शक्नुमः। किञ्चित् किं वदामः, अन्यरूपाणि भवन्ति, विरलतया भवन्ति। अतः एव वयं सामान्यतया वदामः सामान्यतया यदा समासं वयं पठितवन्तः, तत्रापि यद्यपि तत्पुरुषः अनन्तरं कर्मधारयः द्वन्द्वः द्विगु इति विभजनं कृतं, तथापि केचन समस्तपदानि सन्ति, किन्तु तेषां स्थानं कुत्र इति वयं वक्तुं न शक्नुमः। तादृशपदानि सन्ति, ते सर्वे इदानीं दोषाय सन्ति, अतः तानि पदानि अशुद्धानि इति पाणिनिः वक्तुं न इष्टवान्। अस्तु, अस्माकं टेम्प्लेट् मध्ये न सन्ति, अतः एव सः एक पृथक् कृतवान् केवलसमासः इति। तद् केवलसमासः इति अर्थः तत्पुरुषमध्ये अपि नास्ति, दिगु मध्ये नास्ति, कर्मधारे मध्ये नास्ति, अव्ययीभाव मध्ये नास्ति, किन्तु तद् समस्तपदमेव। अतः तादृशसूत्राणि सन्ति, सर्वमस्ति। कारणं भाषा सामान्यभाषा न, बहु पुरातनभाषा। आदिकवि वाल्मीकितः अनन्तरं अत्र इतिहासकाल, बहु पुरातनभाषा। कति वर्षाणि पूर्वम् एतस्य भाषायाः प्रयोगः जातः इति वयं निश्चयेन वक्तुं न शक्नुमः। अतः एतत् सर्वं भवति एव। अतः एव अत्र वयं किं कुर्मः इत्युक्ते शिष्टप्रयोगः, यथा गुरुजनैः उक्तम् अथवा वैयाकरणैः उक्तं तादृशं वयं गच्छामः। शिष्टम् अनुसृत्य अस्माकं पदप्रयोगः अथवा वाक्यप्रयोगः भवतु इति एव निर्देशः। अत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छन्तु, नो चेत् वयं द्वितीयपुस्तकं स्वीकुर्मः। समपाठे किमपि सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयम् अग्रे गच्छामः। अग्रे गच्छामः वा? अस्तु, द्वितीयपाठः पुटसङ्ख्या 27 तद्धितान्ताः। ऐरावतः ऐन्द्रः गजः
अत्र ऐन्द्रः इति एकपदम् अस्ति, तद्धितपदं, तद्धितान्तपदम्। इन्द्रस्य सम्बन्धः, इन्द्रः एव यजमानः तस्य, अत्र गजस्य यजमानः इन्द्रः, अतः एकः सम्बन्धः अस्ति। अतः ऐन्द्रः पदं कथं भवति इत्युक्ते इन्द्र प्लस् तद्धितप्रत्ययः अण्, तद् ऐन्द्र इति भवति। पुनः एतद् विशेषणं भवति। अत्र गजः पुल्लिङ्गः इति कारणात् ऐन्द्रः गजः भवति। इन्द्रस्य सभा भवति चेत् ऐन्द्री सभा, सभा स्त्रीलिङ्गपदम् इति कारणात् ऐन्द्री सभा भवति। वनं भवति चेत् नपुंसकलिङ्गम् इति कारणात् ऐन्द्रं वनं भवति। अतः एतद् अत्र अस्मिन् अर्थे विशेषणम् इति कारणात् विशेष्यस्य लिङ्गम् अनुसरति। पुनः अत्र वयं पश्यामः चेत् ऐन्द्रः, इन्द्र इकार आदिवृद्धिः, आदि इत्युक्ते आदिस्वर, यदा वृद्धिः गुण, वृद्धिः इत्युक्ते तत् सर्वं ग्रामेटिकल् पदं, पाणिनिना उक्तपदम्। अतः वृद्धिः इत्युक्ते बलच्चि तादृशं न चिन्तयन्तु। गुण इत्युक्ते अतः सात्विक गुण, राजसिक गुण, तद् गुण पुनः एक ग्रामेटिकल् टर्म्। अतः वृद्धि अक्षराणि, गुण अक्षराणि, अक्षरत्रयम् एव वृद्धि, गुण अक्षरत्रयं। गुण अक्षरम् अ ए ओ, गुण अक्षरत्रयं। वृद्धि अक्षरम् ऐ औ आ, गुण वृद्धि अक्षरत्रयम्। अस्तु, तत्सर्वं व्याकरणविषयः। किन्तु वयं जानीमः आदिवृद्धिः, अत्र पुस्तकेपि दत्तमस्ति, आदिवृद्धिः सामान्यतया भवति, सर्वत्र न भवति। कुत्र भवति इत्युक्ते यदा प्रत्ययः नित् अथवा इण् अण् मध्ये इण् श्रूयते, तद् नित्, इत् इत्युक्ते तस्य लोपः भवति। तस्य अण्, तस्य कार्यं किं, नकारस्य लोपः भवति, किन्तु पूर्वम् एकं कार्यं कृत्वा लोपः भवति। किं कार्यम्? आदिस्वरस्य वृद्धिं कारयित्वा लोपः भवति। तन्निमित्तम् अत्र एक अनुबन्धः अण्। अत्र तद्धितविषये एक नित् आदिवृद्धिं कारयति, इञ् तदपि वृद्धिं कारयति, इक् तदपि वृद्धिं कारयति। अतः अक्षरत्रयमस्ति चेत् तत्र निश्चयेन वृद्धिः भवति। तादृशपदानि अपि वयं पश्यामः, तदा वयम् अवगन्तुं शक्नुमः। अस्तु, अग्रे वयं भारतीयाः, बहु परिचितपदम्। इदानीं पश्यतु, अत्र बहूनि पदानि परिचितानि पदानि एव, किन्तु तानि पदानि तद्धितान्तपदानि इति वयं न जानीमः, तावदेव। अतः नूतनपदानि केचन सन्ति, किन्तु सामान्यतया अधिकपरिचितानि पदानि एव अत्र दत्तानि। वयं भारतीयाः, अत्र भारतीयाः स्थूल अक्षरैः मुद्रितं पदम् इति कारणात् तद् तद्धितपदम्। अनन्तरम् अत्र पश्यामः चेत् भारतं, भारत प्रातिपदिकं, तस्मात् परे च इति एक तद्धितप्रत्ययं वयं योजयामः चेत् भारतीया, भारतीयाः, भारतीय भवति, सुप् एव, भारतीय इति प्रातिपदिकं। तदनन्तरम् इच्छानुसारं सुप् योजयामः चेत् बहुवचन आवश्यकं चेत् बहुवचन सुप्, एकवचनम् आवश्यकं चेत् एकवचन सुप्, भारतीयः अथवा भारतीयाः तादृशं भवति। च इति एव अत्र दत्तमस्ति, प्रत्ययः च, किन्तु तस्य आदेशः ईय, सर्वं पाणिनिना दत्तमस्ति। च स्थाने ईय इति आदेशः भवति। अनन्तरम् अत्र अर्जुने शौर्यम् अस्ति, शूरस्य भावः, भावार्थे तद्धितम्। अत्र शौर्यं, शूर प्लस् एक तद्धितप्रत्ययः, प्रत्ययः ष्यञ्ज्, यत् सर्वम् अत्र पुस्तके न दत्तमस्ति, अतः एक जनरल् नालेज् एव भवन्तः स्वीकुर्वन्तु। अत्र अस्माकं परीक्षा मध्ये कीदृशप्रत्ययः सर्वं न पृच्छन्ति, रूपं जानीमः चेत् पर्याप्तम्। अनन्तरं तस्य विग्रहवाक्यं लेखनीयं। शौर्यम् इत्युक्ते शूरस्य भावः इति लेखनीयम्। अनन्तरं अत्र प्रत्ययः ष्यञ्ज्, ष्यञ्ज् इति अत्र किमपि एक प्रत्ययं पश्यामः चेत् तत्र केचन अक्षराणि सन्ति, तानि अनुबन्धनिमित्तम् अत्र योजितानि, तेषां कार्यम् अस्ति।
कार्यं कृत्वा ते लोपः भवन्ति। अवशिष्टः यकारः एव, अतः एव यकारः सूयते। तद् ङित् इति कारणात् अत्र आदिवृद्धिं कारयित्वा शौर्यम् इति भवति। तद् नपुंसकलिङ्गे भवति। षञ्ज् सर्वदा नपुंसकलिङ्गे भवति। अनन्तरं पुष्पे कोमलत्वम् अस्ति। अत्र पश्यतु, कोमलत्वं, कोमल प्रातिपदिकम्। अत्र आदिवृद्धिः अस्ति वा? नास्ति। कोमल एव तिष्ठति। अनन्तरं कोमलत्वं तदपि एकः भावविषयः। त्व इति एकः प्रत्ययः। कोमल प्लस् त्व, कोमलत्वं, तदपि सर्वदा नित्य नपुंसकलिङ्गे भवति। षञ्ज् अपि नित्य नपुंसकलिङ्गे भवति। अतः एव शौर्यं, धैर्यं सर्वम्। अनन्तरं त्वा अपि कोमलत्वं, मधुरत्वं सर्वं नपुंसकलिङ्गे भवति। भावार्थे तद्धितप्रयोगः। अनन्तरं समानार्थे पश्यतु, षञ्ज् भवतु, त्वा भवतु, अथवा इदानीं वयं पठामः किल मधुरता, तल् प्लस् ताप् समानार्थे भवति, भावार्थे भवति। किन्तु प्रत्ययाः भिन्नाः इति कारणात् रूपाणि भिन्नानि भवन्ति। अत्र भाषणे मधुरता भवेत्। मधुरता तद् स्त्रीलिङ्गपदं। मधु, अत्रापि आदिवृद्धिः नास्ति, मधु एव। मधु प्लस् तल् इति एकः प्रत्ययः, तद्धितप्रत्ययः तल्। तल् मध्ये इल् लोपः भवति, तकारः एव अवशिष्टः। अत्र एतद् कित् नास्ति, नित् नास्ति, ङित् नास्ति इति कारणात् आदिवृद्धिः नास्ति। अतः मधु एव तिष्ठति। अनन्तरं मधुरत इति भवति। मधुरत। अनन्तरं ताप्, स्त्री, नित्यस्त्रीलिङ्गं। तल् प्रत्ययः नित्यस्त्रीलिङ्गे भवति इति पाणिनिना उक्तमस्ति इति कारणात् टाप् योजयामः। अतः मधुरता, अनन्तरं ताप् योजयित्वा मधुरता, भाषणे मधुरता अस्ति। रामः, अत्र पश्यतु, भिन्न तद्धितान्तपदानि अत्र दर्शितानि सन्ति। एकैकपदं यद्यपि अस्माकं परिचितपदं, तदापि तस्य रूपं कथं भवति इत्युक्ते प्रातिपदिकेभ्यः परं विभिन्न तद्धित प्रत्ययानां योजनेन पदप्राप्तिः भवति इति दर्शयितुम् अत्र स्थूल अक्षरैः एतानि पदानि मुद्रितानि सन्ति। रामः गुणी, रूपवान्, शक्तिमान् च। अत्र पश्यतु, अन्य प्रत्ययाः। गुणी इत्युक्ते कः अर्थः? अस्य गुणः अस्ति इति गुणिन्, गुणप्रातिपदिकम्। अत्र प्रत्ययः अस्ति, इनि इति एकः प्रत्ययः, तद्धितप्रत्ययः। गुण प्लस् इनि मध्ये इकारः गच्छति, गुण इन्, गुणिन्, नकारान्त प्रातिपदिकं मिलति। गुणिन्, शास्त्रिन्, तादृशं तद्धितप्रत्ययः। इनि इति एकः तद्धितप्रत्ययः। गुणिन् एव प्रातिपदिकं, गुण प्लस् इन्, गुणिन्। अनन्तरं गुणिन् पुल्लिङ्गे तद् गुणिन् एव गुणी इति भवति। नकारस्य लोपः भवति, अनन्तरं तत्र विद्यमान स्वरस्य दीर्घः भवति। गुणिन् गुणी भवति, राजन् राजा भवति। समान गुणिन् प्रातिपदिकं पुल्लिङ्गे भवति, पुल्लिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति। नपुंसकलिङ्गे अपि गुणिन् नपुंसकलिङ्गे किं भवति इत्युक्ते नकारस्य लोपः भवति, पूर्वस्वरस्य गुण दीर्घः न भवति। अतः किं भवति? गुणिन् गुणी एव भवति। मम मित्रं गुणी अस्ति, ह्रस्व गुणी। अनन्तरं एषः गोपालः गुणी अस्ति, पुल्लिङ्गः इति कारणात् गुणी अस्ति। अनन्तरं स्त्रीलिङ्गे किं करणीयं? गुणिन् प्रातिपदिकम्। अत्र ङीप् इति एकः स्त्रीप्रत्ययं योजयित्वा गुणिनी
मन्त्रिन् मन्त्री मन्त्रिणी रोगिन् रोगी रोगिणी अतः अत्र इ इति सी प्रत्ययं योजयित्वा अत्र रूपं मिलति गुणि गुणी पुल्लिङ्गे गुणिनी स्त्रीलिङ्गे गुणि ह्रस्व नपुंसकलिङ्गे भवति अनन्तरम् अत्र अन्येकमस्ति रूपवान् वान् रूपवान् तत्र रूपं रूप इति प्रातिपदिकं परे एक मत्तु प्रत्ययः तस्य नाम मत्तु प्रत्ययः अस्य अस्ति इति मत्वार्थ प्रत्ययः इनि अनन्तरं मतुप् सर्वं मत्वार्थे अस्य अस्ति अथवा अस्मिन् अस्ति इति अर्थे एतत् मत्तु प्रत्ययः मतु प्रत्यय मध्ये किम् अवशिष्टं भवति इत्युक्ते मत् एव अवशिष्टं भवति शक्ति प्लस् मत् शक्तिमत् इति प्रातिपदिकं मिलति तद्धितान्तः शक्तिमत् भवत् शब्दवत् भवत् एव भवान् भवति भगवत् शब्दः भगवान् भवति तादृशं शक्तिमत् शक्तिमान् बुद्धिमत् बुद्धिमान् इति रूपं भवति पुल्लिङ्गे स्त्रीलिङ्गे किं भवति शक्तिमत् स्त्रीलिङ्गरीत्या पदम् आवश्यकं चेत् तत्र स्त्रीप्रत्ययं योजयतु इ शक्तिमती बुद्धिमती शक्तिमत् अनन्तरं नपुंसकलिङ्गे रूपम् आवश्यकं चेत् शक्तिमत् जगत् शब्दवत् भवति जगति जगति जगन्ति तादृशं शक्तिमत् शक्तिमत् एव तिष्ठति जगत् जगत् एव भवति किल तादृशं तिष्ठति अतः अत्र मतु प्रत्यये पुल्लिङ्गे भवशब्दवत् रूपाणि भवन्ति स्त्रीलिङ्गे नदी शब्दवत् रूपाणि भवन्ति नपुंसकलिङ्गे जगत् शब्दवत् रूपाणि भवन्ति अन्य एक विषयः अस्ति प्रत्ययः मतुप्येव अस्य अथवा अस्मिन् अर्थे मतु प्रत्ययः मध्ये मत् एव तिष्ठति अन्य सर्वम् अनुबन्धः लोपः भवति किन्तु अत्र पूर्वम् एक प्रातिपदिकमस्ति किल तस्य अन्तिम स्वरः अकारः अथवा आकारः भवति चेत् मकारस्य स्थाने वकारः आदेशः मतु प्रत्यय एव तद् मकारस्य स्थाने वकारः आदेशः इति भवति इति कारणात् वत् भवति अतः रूप अकारः अस्ति इति कारणात् रूपवत् भवति रूपवत् रूपवान् रूपवती स्त्रीलिङ्गे रूपवती पुल्लिङ्गे रूपवान् प्रातिपदिकं रूपवत् अतः किन्तु वत्तुप् इति एकः प्रत्ययः नास्ति सामान्यतया जनाः चिन्तयन्ति मतु प्रत्ययः वत्तु प्रत्ययः न वत्तुप् इति एकः पृथक् प्रत्ययः नास्ति मतुप् एव प्रत्ययः किन्तु यदा पूर्व अक्षरम् अकारः अथवा आकारः भवति चेत् मकारस्य स्थाने वकारः आदेशः इति पाणिनिना उक्तमस्ति अष्टाध्याय्याम् अतः वयं मतु प्रत्ययः एव किन्तु तत्र एक आदेशकारणात् वकारः भवति कदा आदेशः वकारः पूर्व प्रातिपदिकम् अकारान्तः अथवा आकारान्तः भवति चेत् अत्र वकारस्य आदेशः नो चेत् इकार उकार भवति चेत् अत्र मत्येव किमपि आदेशः नास्ति सीता अतः स्त्रीलिङ्गमपि दत्तमस्ति अत्र पश्य सीता गुणिनी रूपवती बुद्धिमती च गुणिनी तस्याः गुणः अस्ति इति कारणात् गुणिनी प्रातिपदिकं किम् अत्र इनि इति एकः प्रत्ययः तद्धितप्रत्ययः गुण प्लस् इनि मध्ये इन् गुणिन् स्त्री आवश्यकम् इति कारणात् इ इति एकः प्रत्ययं स्त्री प्रत्ययं ईप् इति वदामः इ भवति अद् गुणिनी इति रूपं मिलति तद् नदी शब्दवत् अनन्तरं रूपवती अत्र वकारः श्रूयते कारणं रूप अकारान्त इति कारणात् रूपवत् प्रातिपदिकम् अनन्तरं स्त्रीप्रत्ययम् इ योजयति चेत् रूपवती नदी शब्दवत् अनन्तरं बुद्धिमत् प्रातिपदिकं बुद्धि
मतु प्रत्ययः मत् बुद्धिमत् प्रातिपदिकं पुल्लिङ्गे बुद्धिमत् प्रातिपदिकं नपुंसकलिङ्गे बुद्धिमत् प्रातिपदिकं समान प्रातिपदिकं किन्तु रूपं भिन्नं भवति किन्तु यदा स्त्रीलिङ्गम् आवश्यकं चेत् स्त्री प्रत्ययः योजनीयः अतः बुद्धिमत् प्लस् ई बुद्धिमती एतत् सर्वम् अहं भवतः ज्ञानार्थं कदाचित् एतत् सर्वं कथं भवति इति किञ्चित् पूर्वज्ञानं नास्ति चेत् कण्ठस्थीकरणीयम् इति स्थितिः भवति इदानीम् अहं यत् वदामि तत्र कीदृशकारणेन ईदृशपरिवर्तनं भवति प्रक्रियाविषये किञ्चित् अहं वदामि पूर्णतया न वदामि किञ्चित् वदामि चेत् ओ एतेन कारणेन अत्र ईदृशं भवति वा इति भवति एतद् अवगमने मम कष्टमस्ति इति चिन्तयति चेत् त्यजतु अत्र पुस्तके दत्तमस्ति तत् रूपमेव पठतु पर्याप्तं पुल्लिङ्गे भवति चेत् बुद्धिमान् भवति स्त्रीलिङ्गे भवति चेत् बुद्धिमती भवति केन कारणेन अत्र बुद्धिमान् अत्र बुद्धिमती चिन्ता मास्तु अहम् अत्र स्त्रीलिङ्गे भवति चेत् अहं बुद्धिमती इति अहं स्वीकरोमि इति चिन्तयति चेत् तदपि पर्याप्तमेव अस्माकं स्तरे तदेव अपेक्षितविषयः पुष्पं सुगन्धि अत्र एकैकम् अत्र पश्यतु रामः पुल्लिङ्ग अतः पुल्लिङ्गरूपाणि दत्तानि अनन्तरं सीता स्त्रीलिङ्गे इति कारणात् स्त्रीलिङ्गरूपाणि दत्तानि अत्र केवलं द्वयं स्वीकृतमस्ति इनि प्रत्ययः अनन्तरं मतु प्रत्ययः द्वयमपि समानार्थे भवति इति कारणात् अतः एतत् सर्वं भवति अनन्तरं पुष्पं नपुंसकलिङ्गपदं रूपं किं भवति इत्युक्ते सुगन्धिन् सुगन्धः अस्मिन् अस्ति अथवा अस्य अस्ति इति भवति चेत् अत्र इनि इति प्रत्ययः तदेव इन् इति भवति सुगन्ध इन् सुगन्धिन् प्रातिपदिकं नपुंसकलिङ्गे प्रातिपदिकं भवति चेत् किं भवति नकारस्य लोपः भवति अनन्तरं तदेव तिष्ठति अन्य किमपि अत्र टिङ्करिङ्ग् न भवति केवलं पुल्लिङ्गे टिङ्करिङ्ग् भवति पुल्लिङ्गे नकारस्य लोपः अपि भवति अनन्तरं टिङ्करिङ्ग् किम् इत्युक्ते पूर्वविद्यमान ह्रस्वस्वरः दीर्घः भवति किन्तु नपुंसकलिङ्गे किमपि न भवति ब्रह्मन् प्रातिपदिकं ब्रह्म एव भवति किन्तु राजन् प्रातिपदिकं राजा भवति कारणं तत्र पुल्लिङ्ग वा अथवा नपुंसकलिङ्ग वा इति लिङ्गं दृष्ट्वा एतत् सर्वं भवति अत्रापि सुगन्धि ह्रस्व सुगन्धि दीर्घ करोति चेत् पुल्लिङ्गे भवति अत्र सुगन्धि नपुंसकलिङ्ग कारणं पुष्पं नपुंसकलिङ्गपदमिक सुगन्धि वर्णवत् समानमेव मतु प्रत्ययः मत् भवति अतः अत्र वकार आदेशः कारणं वर्ण इति कारणात् वर्णवत् पुल्लिङ्गे अपि वर्णवत् नपुंसकलिङ्गे अपि वर्णवत् स्त्रीलिङ्गे एव स्त्रीप्रत्ययं वयं योजयामः अत्र वर्णवत् अस्ति वर्णवत् नपुंसकलिङ्गपदं कारणं पुष्पं नपुंसकलिङ्गम् इति कारणात् वर्णवत् तस्य रूपं किं भवति प्रातिपदिकं वर्णवत् तस्य रूपं किं भवति जगत् शब्दवत् भवति जगत् शब्दे प्रथमाविभक्ति एकवचनं किं भवति समानमेव भवति प्रातिपदिकं जगत् अनन्तरं पदमपि जगत् जगति जगति जगन्ति अतः अत्र वर्णवत् नपुंसकलिङ्गपदम् अनन्तरं रेणुमत् अत्र किमर्थं मकारः श्रूयते रेणु उकारः अकारः नास्ति आकारः नास्ति इति कारणात् मतु प्रत्यय एव तिष्ठति अत्र किमपि आदेशः वकार आदेशः नास्ति इति कारणात् रेणुमत् तदेव प्रातिपदिकं रेणुमत् पुल्लिङ्गे अपि रेणुमत् प्रातिपदिकं नपुंसकलिङ्गे अपि रेणुमत् प्रातिपदिकं पुल्लिङ्गे रूपं भिन्नं भवति रेणुमान् भवति अत्र नपुंसकलिङ्गे रेणुमत् भवति कारणं पुष्पं नपुंसकलिङ्गपदम् इति कारणात् अत्र किमपि सन्देहः अस्ति वा अत्र यानि पदानि दत्तानि तानि सर्वाणि पदानि सुलभानि अस्माकं परिचितानि पदानि एव वयं पूर्वं न ज्ञातवन्तः एतानि पदानि तद्धितान्तपदानि इति इदानीं वयम् अवगच्छामः एतानि पदानि तद्धितान्तपदानि इति सुगन्धि पुष्पम् अत्र कीदृशविग्रहवाक्यमिति सुगन्धः अस्मिन् अस्ति इति सुगन्धि इति लिखामः चेत् तत् पर्याप्तम् अनन्तरम् ऐन्द्रः तदपि अहं पूर्वम् उक्तवान् यत् विशेषणं भवति इति कारणात् अयम् इति पुल्लिङ्गं सूचयति इन्द्रस्य अयम् ऐन्द्रः गजः इन्द्रस्य इयम् इदं शब्दः एव सर्वम् इयं बालिका अयं बालकः इदं शरीरम्
अतः अयम् इयम् इदं पुल्लिङ्गे अयं भवति, स्त्रीलिङ्गे इयं भवति, नपुंसकलिङ्गे इदं भवति। अतः अत्र इयम् इन्द्रस्य इयं सभा, इन्द्रस्य सभा ऐन्द्री सभा, इन्द्रस्य वनम् ऐन्द्रं वनं, नपुंसकलिङ्गे इति कारणात् ऐन्द्रं वनम्। अनन्तरं शिवः शैव, शैव बहु परिचितपदम्। शिवः अस्य देवता इत्यस्मिन् अर्थे शैव। अत्र एक अस्य देवता इत्यस्मिन् अर्थे अण् प्रत्ययः भवति। शिव प्लस् अण् एक नित् इति कारणात् अत्र आदिवृद्धि शैव, शैवः भवति। सुप् योजयामः चेत् शैवः। शैवः इत्युक्ते तस्य देवः शिवः इति अर्थे। अनन्तरं तस्य वासः अपि शैव, शिवस्य वासः शैव। अस्तु। विष्णु समानमेव अण्। वैष्णवः, वैष्णवः इत्युक्ते कः अर्थः? विष्णुः अस्य देवता इति अर्थे वैष्णवः। समुद्रः सामुद्रः, अत्र सर्वम् अण् इति कारणात् आदिवृद्धि भवति। अनन्तरम् अत्र भारतीयः, विदेशीयः, मानवीयः, नाटकीयः, ईय श्रूयते किल, तत्रापि च इति एकः प्रत्ययः, तस्य आदेशः ईय। अतः विदेश प्लस् च, विदेश प्लस् ईय, विदेशीय। अत्र आदिवृद्धिः न भवति, कारणम् अत्र नित् नास्ति, कित् नास्ति, ङित् नास्ति। विदेशीय, भारतीय, ईय। अनन्तरं नाटकीय, नाटक प्लस् ईय। ईय इति प्रत्ययः नास्ति, च एव तद्धित प्रत्ययः, च स्थाने ईय आदेशः, तदपि अत्र दत्तमस्ति। ईय इति दत्तम्, ईय प्रत्ययः, ईय प्रत्ययः इति दत्तं, तद् आदेशकारणात् ईय भवति। अनन्तरं भावार्थकतद्धितान्तः, भावं सूचयति। इदानीं पूर्वं दृष्टवन्तः, अर्जुनः शूरः, अर्जुनः शूरः, शूरभावम् अस्मिन् अस्ति। अर्जुने शूरभावः अस्ति इति वदतु। अतः अर्जुने शूरभावः, तस्य एक तद्धितपदं प्रयोगं कुर्मः इति चिन्तयामः चेत् अर्जुने शौर्यम् अस्ति। शौर्यम् अत्र कीदृश प्रत्ययः इत्युक्ते षञ्ज् इति एकः प्रत्ययः, षञ्ज्। अत्र इङ् इति कारणात् एतत् आदिवृद्धिः भवति, ङित् इति कारणात्। शूर उ, तस्य आदिवृद्धिः औ, उ वृद्धिः औ, आदि स्वरः शु इति कारणात् आदिवृद्धिः इति वयं वदामः। अनन्तरं यकारः एव अवशिष्टः, इष् लोपः भवति, इञ् अपि लोपः भवति, यकारः अवशिष्टः, अतः यकारः श्रूयते। शौर्यं, शूर शौर्यं। यद् नित्यनपुंसकलिङ्गे भवति इति कारणात् रूपं शौर्यं भवति। यत् षञ्जि प्रत्ययः नित्यनपुंसकलिङ्गे भवति, शौर्यं, धैर्यं, तादृशं भवति। अनन्तरं कोमलस्य भावः, भावविषये कश्यञ्जि प्रत्ययः भवति, भावविषये त्वा इति एकः प्रत्ययः भवति, भावविषये तल् इति एकः प्रत्ययः भवति। अतः रूपत्रयं समान अर्थे रूपत्रयं मिलति। अत्र पश्यामः, कोमलस्य भावः कोमलत्वं, कोमलत्वं कोमल प्लस् त्वा इति तद्धितप्रत्ययः कोमलत्व, तद् नित्यनपुंसकलिङ्गे भवति इति कारणात् कोमलत्वं। स्पष्टम्? अत्रापि आदिवृद्धिः नास्ति, कारणं त्वा एकः प्रत्ययः, तत्र नित् नास्ति, ङित् नास्ति, कित् नास्ति इति कारणात् तद् अत्र आदिवृद्धिः नास्ति, कोमल कोमल एव तिष्ठति, कोमलत्वं नपुंसकलिङ्गे भवति। अनन्तरं मधुरस्य भावः, इति सर्वं भावविषये, शूरस्य भावः भवतु अथवा मधुरस्य भावः भवतु अथवा कोमलस्य भावः भवतु, भावविषये, भावविषये अत्र प्रत्ययत्रयम् अस्ति इति कारणात् रूपत्रयं मिलति। शौर्यम् इति पदं मिलति, शूरता इति पदं मिलति,
अनन्तरं शूरत्वम् इति पदं मिलति। अत्र मधुरता दत्तमस्ति। मधुरस्य भावः मधुरता। मधुरता कथम् आगतं? मधुर प्लस् तल् प्रत्यय मध्ये लकारः लोपः भवति, तकारः शिष्टः, मधुरता भवति। अनन्तरं तद् नित्य स्त्रीलिङ्गे भवति इति कारणात् स्त्री प्रत्यय टाप् योजयामः, मधुरता। अतः मधुरता इति रूपं प्राप्तम्। ष्यञ्ज् अत्र दत्तमस्ति यकारः अनन्तरं त्वं ता भावार्थक तद्धित प्रत्ययः इति अत्र दत्तमस्ति। एतत् सर्वम् एतद् चलतु, किन्तु सामान्यतया पाणिनिना ईदृशं न उक्तं। त्वम् इति न उक्तं, त्वा एव। इम् केन कारणेन आगतम् इति नित्य नपुंसकलिङ्गम् इति कारणात् इम् आगतम्। अनन्तरं ता इति न उक्तं, तल् इत्येव उक्तं। तद् नित्य न स्त्रीलिङ्गे भवति इति कारणात् तल् प्लस् ता आ योजयामः, तद् अनन्तरं लकारस्य लोपो भवति, ता प्लस् आ ता भवति इति कारणात् ता इति सूचितमस्ति। अस्माकम् आरम्भिकस्तरे यद् पर्याप्तम् इति एतेषां चिन्तनं। तदपि पर्याप्तमेव। अस्माकं परीक्षा दृष्ट्या य प्रत्ययः, त्वं प्रत्ययः, ता प्रत्ययः लिखति चेत् तद् पूर्ण अङ्कान् मिलति एव। अनन्तरं या त्वं तद् अहम् उक्तवान्। ष्यञ्ज् यकारः भवति, ष्यञ्ज् नित्य नपुंसकलिङ्गे भवति। अनन्तरं त्वा तदपि नित्य नपुंसकलिङ्गे भवति। अनन्तरं तल् प्रत्यय नित्य स्त्रीलिङ्गे भवति। तदपि अत्र दत्तमस्ति। तदेव धैर्यं, धीरत्वं, धीरता समानार्थः। धैर्यं यत् बोधयति अर्थं, तदेव धीरत्वं भवति, बोधयति, तदेव धीरता बोधयति। किन्तु भिन्न भिन्न पदानि, कारणं भिन्न भिन्न प्रत्ययाः सन्ति। भिन्न भिन्न प्रत्ययाः सन्ति इति कारणात् भिन्न भिन्न एतद् लिङ्गेषु भवन्ति। अत्र धैर्यं नपुंसकलिङ्गे भवति, अनन्तरं धीरत्वं नपुंसकलिङ्गे भवति, धीरता स्त्रीलिङ्गे भवति। अत्र यावत्पर्यन्तं किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु, नो चेत् अग्रे गच्छामः। अस्तु, अग्रे गच्छामः। अनन्तरं गुणिनि शब्दं वयं पठितवन्तः एव। गुणि, गुणिनौ, गुणिनः, गुणिनं, गुणिनौ, गुणिनः, गुणिना, गुणिभ्यां, गुणिभिः, एतत् सर्वं वयं पठितवन्तः एव। अतः तद् गुणिन् शब्दं वयं स्वीकृतवन्तः, तद् कथम् आगतम् इति अत्र दर्शितमस्ति। गुणः अस्य अस्ति इति गुणिन्। अत्र प्रत्ययः इनि, गुण प्लस् इनि, इनि मध्ये अन्तिम इकारः लोपः भवति इति कारणात् इन् एव अवशिष्टः भवति। गुण इन्, गुणिन्, तदेव गुणिन् प्रातिपदिकं। गुणिन् प्रातिपदिकं पुल्लिङ्गे किं भवति? नकारस्य लोपः भवति, पूर्वविद्यमानस्वरः दीर्घः भवति इति कारणात् गुणिन् गुणी रूपं भवति प्रथमाविभक्ति एकवचने। अनन्तरम् अत्र स्त्रीलिङ्गम् अपेक्षितं चेत् किं करणीयं? स्त्रीप्रत्ययं योजयामः। गुणिन् प्लस् इ योजयतु, नीप् इ योजयतु। अत्र गुणिनी इति पदं मिलति। तदेव अत्र दत्तमस्ति, गुणिनी। अनन्तरं नपुंसकलिङ्गम् अपेक्षितं चेत् प्रातिपदिकं गुणिन्, नकारस्य लोपः भवति। अत्र केवलं गुणि तिष्ठति। यदा नपुंसकलिङ्गे केवलं नकारस्य लोपः भवति, अन्य किमपि टिङ्करिङ्ग् न भवति। अतः एव अत्र पुल्लिङ्गे गुणि प्रथमाविभक्ति एकवचनरूपम्। एषः गुणी, एषा गुणिनी, एतत् मित्रं गुणि, मम मित्रं गुणि। मित्रं नपुंसकलिङ्गे इति कारणात् अत्र नपुंसकलिङ्गे रूपम्। अनन्तरं समानं यत् वयं दृष्टवन्तः तदेव अत्र पुनः दर्शितमस्ति। बलम् अस्य अस्ति इति बलवान्। बलवान् किं भवति? मतुप् प्रत्ययः। बल प्लस् मतुप्, पूर्वम् अकारः बल अकारान्तः इति कारणात् मत् स्थाने वत्, अतः बलवत् प्रातिपदिकं। तदेव पुल्लिङ्गे बलवान्, भगवत् भगवान्, भवत् भवान्, बलवत् बलवान् भवति। अनन्तरं तत्र अस्तु, अहं मतु प्रत्ययं न इच्छामि, अहम् इन् प्रत्ययं, समानार्थे इन्, इनि इति प्रत्ययः अस्ति किल, तद् योजयति चेत् बल प्लस् इनि, तद् किं भवति?
बलिन् बलिन् पुल्लिङ्गे बली भवति नकारस्य लोपो भवति दीर्घं भवति गुणिन् शब्दवत् भवति बलिन् बली गुणिन् गुणि रोगिन् रोगी इति रूपाणि भवन्ति अनन्तरं धन धनवान् धनवान् तत्र मतु प्रत्ययः धनी तत्र इनि प्रत्ययः दण्ड अस्य अस्ति इति दण्डवान् तत्र दण्डवान् मतु प्रत्ययः प्रातिपदिकं दण्डवत् अनन्तरं दण्डी दण्ड प्रातिपदिकं प्लस् इनि इति तद्धित प्रत्ययं योजयामः चेत् दण्डिन् मिलति दण्डिन् एव दण्डी शास्त्रिन् शास्त्री मन्त्रिन् मन्त्री सर्वम् इनि प्रत्ययकारणात् ईदृश प्रातिपदिकं मिलति सर्वं मन्त्रिन् तद् प्रातिपदिकमपि एक तद्धित प्रातिपदिकं मन्त्री एक तद्धित पदं बहु परिचित पदं मन्त्री किन्तु मन्त्री एक तद्धितान्त पदम् अनन्तरं विद्या मतु योजयति चेत् विद्यावान् कारणं किं विद्या आ अस्ति इति कारणात् वत् वकारः श्रूयते विद्यावान् शक्ति इकारः अकारः आकारः नास्ति इकारः अस्ति चेत् मतुप् तत्र किमपि आदेशः नास्ति शक्तिमत् प्रातिपदिकं शक्तिमान् श्री श्रीमान् श्रीमत् प्रातिपदिकं मतु प्रत्यय एव धृति धृतिमान् धृतिमत् प्रातिपदिकम् यत् मया उक्तम् आ भवति चेत् वान् वान् श्रूयते इति अत्र लिखितम् अस्ति नो चेत् इकार उकार भवति चेत् मान् इति श्रूयते अन्ते अनन्तरं स्त्रीलिङ्गे निमित्तं तस्य प्रत्ययं योजयामः नपुंसकलिङ्गे निमित्तं नपुंसकलिङ्गे रूपं मिलति गुणिन् अत्र नकारः लोपः भवति अत्र गुणि ह्रस्व गुणि भवति नपुंसकलिङ्गे पुल्लिङ्गे गुणि दीर्घ इ भवति अस्तु इदानीं वयम् अभ्यासं कुर्मः तदा अत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु सन्देहः नास्ति चेत् वयम् अभ्यासं कुर्मः तदा इतोपि सम्यक् भवति अत्र पुटसङ्ख्या 32 अत्र आङ्ग्लपुस्तके उदाहरणानुसारं तद्धितान्तानि पदानि लिखत अत्र दत्तमस्ति उदाहरणं शूरस्य भावः शौर्यं शूरता शूरत्वं त्रयमपि समान अर्थं बोधयति अर्थभेदः नास्ति किन्तु भिन्नानि पदानि शौर्यं कथम् आगतम् इत्युक्ते षञ्ज् इति एक तद्धित प्रत्ययकारणात् शौर्यं शूर प्लस् षञ्ज् शौर्यं तद् नित्य नपुंसकलिङ्गे भवति अनन्तरं शूर प्लस् तल् प्लस् टाप् अद् तल् प्रत्यये नित्य स्त्रीलिङ्गे भवति इति कारणात् शूरता अनन्तरं शूरत्वं शूर प्लस् त्वा इति एकः प्रत्ययः तद् नित्य नपुंसकलिङ्गे भवति इति कारणात् शूरत्वं समानम् इदानीं वयं पश्यामः धीरस्य भावः कोऽपि वदति वा धैर्यं धैर्यम् अनन्तरं पदत्रयम् आवश्यकम् धैर्यं धीरता धीरत्वं धीरत्वम् उत्तमम् अत्र पश्यतु धैर्यम् अत्र आदिवृद्धिः कारणं षञ्ज् एक ङित् इति कारणात् धैर्यं किन्तु अत्र धीरता आदिवृद्धिः नास्ति कारणं तद् तल् प्रत्ययः अत्र वृद्धि निमित्तं किमपि सूचना नास्ति तद् कित् नास्ति नित् नास्ति ङित् नास्ति इति कारणात् अत्र आदिवृद्धिः नास्ति अतः एव धीरता अनन्तरं धीरत्वं त्व एकः प्रत्ययः तत्र नित् नास्ति कित् नास्ति ङित् नास्ति केवलम् अनुबन्धे इण् अथवा इञ् अथवा इक् श्रूयते चेत् तत्र आदिवृद्धिः भवति नो चेत् न भवति सर्वं ट्यागिङ्ग् पाणिनिना कृतमस्ति अतः एव अत्र धीरत्वम् इति रूपं मिलति तादृशमेव अत्र शौर्यम् आदिवृद्धिः अस्ति अनन्तरं शूरता आदिवृद्धिः नास्ति शूरत्वम् आदिवृद्धिः नास्ति एतत् किञ्चित् पूर्वज्ञानम् अस्ति चेत् अस्माकं भ्रमणं न भवति नो चेत् कदाचित् अत्र
शूरता वा अथवा अन्य किमपि रूपं वा एतत् सर्वं भ्रमणं भवितुमर्हति तन्निमित्तम् अहम् उक्तवान् अनन्तरं वीरस्य भावः वीर्यं वीरता वीरता वीरत्वं वीरता वीरत्वम् अत्र वीर्यम् इति सम्यक् भवान् उक्तवान् वैर्यम् इति न उक्तवान् वीर्यमेव कारणम् अत्र अन्य एकः प्रत्ययः यत् तत् तेन कारणेनैव वयं वदामः वयं स्वयं एतत् न कुर्मः प्रयत्नं यथा शिष्टं तदनुसृत्य कुर्मः इति अत्र ष्यञ्जि यकारः एव ष्यञ्जि इति भवति चेत् तत्र प्रत्ययः भवति चेत् आदिवृद्धिः भवति यत् इति प्रत्ययः भवति चेत् तदपि तद्धित प्रत्ययः एव तत्र आदिवृद्धिः नास्ति अतः एव वीर्यम् इति पदं मिलति अस्तु कुत्र एतत् ष्यञ्जि कुत्र यत् अहं कथं जानामि इति प्रश्नं पृच्छति चेत् अहमपि न जानामि अतः किं करणीयम् अत्र पाणिनिना किम् उक्तम् इति द्रष्टव्यं तद् अस्माकं स्तरे नास्ति इति कारणात् पुस्तके दत्तमस्ति तद् वयं स्वीकुर्मः अस्तु मधुरस्य भावः माधुर्यं माधुर्यं मधुरता मधुरत्वं मधुरत्वं कारणम् अत्र माधुर्यं ष्यञ्ज् अनन्तरं मधुरता तल् अनन्तरं मधुरत्वं त्वा इति प्रत्ययः लवणस्य भावः लावण्यं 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 लवणता लवणता लवणत्वम् उत्तमम् उत्तमं कठिनस्य भावः काठिन्यं कठिनतः कठिनतः शुद्धम् अशुद्धम् अशुद्धं कठिनता नित्यस्त्रीलिङ्गं तल् प्रत्यय नित्यस्त्रीलिङ्गं कठिनता एव कठिनता कठिनत्वं कठिनत्वम् उत्तमं सुन्दरस्य भावः सौन्दर्यं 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 उत्तमं सुन्दरता सुन्दरत्वं सुन्दरत्वम् उत्तममेव अनन्तरं अग्रे एक अभ्यासः उदाहरणं गुणः अस्य अस्ति इति गुणी गुणवान् प्रत्ययतो इनि प्रत्ययः प्रातिपदिकं गुणिन् तदेव गुणी अभवत् अनन्तरं समानार्थे मतु प्रत्ययः तदेव गुणवत् अभवत् कारणं वकारः केन कारणेन इत्युक्ते पूर्वविद्यमान गुण अकारान्तः इति कारणात् मतुप् स्थाने वतुप् अतः वकारः श्रूयते गुणवान् गुणी गुणवान् द्वयोः मध्ये किमपि भेदः नास्ति समान अर्थे भवति किन्तु द्वयमपि तद्धितान्तपदं भिन्न पदं किन्तु समान अर्थं सूचयति दण्डः अस्य अस्ति इति दण्डी दण्डवान् उत्तमम् अत्र पश्यतु अस्य अस्ति अतः पुल्लिङ्गपदम् इति सूचनार्थम् अत्र अस्य स्त्रीलिङ्गे भवति चेत् अस्याः इति भवति अस्तु अनन्तरं धनम् अस्य अस्ति इति धनी धनवान् बलम् अस्य अस्ति इति बली बलवान् बली दीर्घं भवति प्रातिपदिकं किं बली तस्य प्रातिपदिकं बल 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 बली इति भवति उक्तवती किल पदं तस्य प्रातिपदिकं किं बलिन् बलिन् उत्तमम् उत्तमं बलिन् अनन्तरं बलवान् इति उक्तवती किल तस्य प्रातिपदिकं किं बलवत् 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 एव बलवान् भगवत् भगवान् भवत् भवान् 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 इति कतिवारं वयम् अस्माकं शिबिरेषु उक्तवन्तः प्रातिपदिकं भवत् अनन्तरं शक्रम् अस्य अस्ति इति शक्री दीर्घं शक्रवान् शक्री शक्रवान् शिखा अस्य अस्ति इति शिखावान् शिखी
आरम्भे शिखि इनि प्रत्ययः इति कारणात् शिखि अनन्तरं मतु प्रत्ययः इति कारणात् शिखावान् अनन्तरं शूलम् अस्य अस्ति इति शूली शूलवान् शूली शूलवान् अग्रे गच्छामः उदाहरणं श्रीः अस्य अथवा अस्याः अस्ति इति श्रीमान् श्रीमती अत्र पुल्लिङ्गपदम् अनन्तरं स्त्रीलिङ्गपदं पदं द्वयमपि दत्तमस्ति अतः अस्माभिः द्वयमपि वक्तव्यम् इदानीं पश्यतु शक्तिः अस्य अस्ति इति वदतु किं भवति शक्तिमान् शक्ति एकनिमिषं शक्तिः अस्य अस्ति इति शक्तिमान् शक्तिः अस्याः अस्ति इति शक्तिमती किमर्थम् एतत् अहं उक्तवान् इत्युक्ते यदा शक्तिमती तस्य विग्रहवाक्यं लिखतु इति वदति चेत् शक्तिः अस्याः अस्ति इति लेखनीयं शक्तिमान् पदं दत्वा अस्य विग्रहवाक्यं लिखतु इति पृच्छन्ति चेत् शक्तिः अस्य अस्ति इति लेखनीयं तन्निमित्तमेव अत्र दर्शितमस्ति धृतिः अस्य अथवा अस्याः अस्ति इति धृतिमान् धृतिमती उत्तमं मतिः अस्य अस्ति अथवा अस्याः अस्ति इति मतिमान् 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 मतिमति मतिमती मतिमति मतिमती अत्र प्रातिपदिकं मतिमत् एव मत्तु प्रातिपदिकं सर्वम् उ गच्छति एव उप् गच्छति मतिमत् मतिमत् स्त्रीलिङ्गं योजयति मतिमती तद् बहु सुलभं भवति मतिमती तस्य विग्रहवाक्यं वदतु मति अस्याः अस्ति इति उत्तमं मतिः अस्याः अस्ति इति तदेव विग्रहवाक्यं मतिमती मतिमान् तस्य विग्रहवाक्यं लिखतु मतिः अस्य अस्ति अस्ति इति न मतिः अस्य अस्ति इति अपि लेखनीयं केवलं मतिः अस्य अस्ति तद् शुद्धं भवति मतिः अस्य अस्ति इति लेखनीयम् अनन्तरं बुद्धिः अस्य अथवा अस्याः अस्ति इति बुद्धिमान् बुद्धिमती दीर्घ ई नदी शब्दवत् भवति तद् बुद्धिमान् तद् भवत् शब्दवत् रूपाणि भवन्ति अनन्तरं बुद्धिमती नदी शब्दवत् रूपाणि भवन्ति कान्तिः अस्य अथवा अस्याः अस्ति इति कान्तिवान् कान्तिमती कान्तिमान् कान्तिमती कान्तिमान् कान्तिमती कान्तिमान् तस्य विग्रहवाक्यं लिखतु कान्तिः अस्य अस्ति अस्ति इति कान्तिमती तस्य विग्रहवाक्यं वदतु कान्तिः अस्याः अस्ति इति उत्तमम् उत्तमं भवन्तः सम्यक् अवगतवन्तः अग्रिमपाठः अग्रिमवर्गे भवतु एकस्मिन् दिने एव सर्वं वयं पठामः चेत् अधिकभ्रमणं भवति अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयं शान्तिमन्त्रं वदामः सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयं शान्तिमन्त्रं वदामः शान्तिमन्त्रं वदामः वा वदतु भवान् टिङ्करिङ्ग् इति उक्तवान् किल परिवर्तनं तस्य संस्कृतपदं परिष्कारः ओके उत्तमं जि अस्तु अग्रे किमपि अस्ति वा
अस्तु शान्तिमन्त्रं वदामः वा? हाँ जी अहं वदामि वा? सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।